ஸ்ரீமத் பகவத்கீதை 7ஆம் அத்தியாயம் ஞான விஞ்ஞான யோகம். ஸ்ரீ பகவான் உவாச்ச மய்யாசக்த மனாத் பார்த்த யோகம் யுஜ்ஜன்மதாஸ்ரயக அசம்சயம் சமக்ரம் மாம் யதா ஞாஸ்யசி தச்ருணு ஞானம் தேகம் சவிஜ்ஞானம் இதம் வக்ஷ்யாம்யசேஷதக यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमविशिष्यते मनुष्याणां सहस्रेषु कच्चित् यतति सिद्धये यततामपि सिद्धानां गच्छन्मां वेति तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टता अपरेयमिदस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो ययेतं धार्यते जगतो येदत्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु सप्तखे पौरुषं वृषो पुण्यो कन्तः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामकम् बलं बलवतामस्मि कामरागविवर्जितं धर्मावृद्धो भूतेषु कामोऽस्मि परदर्शभ ये चैव सात्विका बहवः राजसास्तामसाश्च ये मत्त ये वेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयै भावैरेभिः सर्वमिदं जगतो मोहितं नाभिजानाति मावेप्यत्परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया बह्रुतज्ञाना आसुरं पावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च परदर्शभ येषां ज्ञानी नित्ययुक्त येह भक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थमहं ससमप्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कर्म कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सदया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवन्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामभि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो मवाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नापि जानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि सार्जुन भविष्याणि च भूतानि मां तु वेत्त न गच्छन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं साधिभूतातिदैवं मां साधयञ्च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः
ఇది శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మవిద్యాయాం యోగశాస్త్రే కృష్ణార్జునసంవాదే జ్ఞానవిజ్ఞానయోగో నామ సప్తమోऽధ్యాయः.